कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदय स तु गान्धिनेयम् आहूय कार्मुकमखच्चलतोपवन्दम् आनेतुमेन महिनो दहिनाथ शायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममना क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरम् बभार सोऽयं रथेन सुकृती भवतो निवासम् गच्छन्मनोरथगणांस्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसम् स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेय किं वक्ष्यते स खलु मां क्व नु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूय क्रमादभिविशन् भवदङ्घ्रिपूतम् वृन्दावनं हरविरिञ्ज सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवाप न पङ्कजाक्ष पश्यन्न वन्दत भवत् विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि तदापि जाता एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृत प्रसृत कर्णरसायनानि पश्यन् प्रमोद सरिदेव किलोह्यमानो गच्छन् भवद्भवन सन्निधिमन्वयासीत् तावत् ददर्श पशुदोह विलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्दम् भूमन् भवन्दमयमग्रज वन्दमन्दर् ब्रह्मानुभूतिरस सिन्धुमिवोध्वमन्दम् सायन्दनाप्लव विशेष विविक्त गात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नादिप्रपञ्चधृतभूषण चारुवेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श नमन्दमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहान्निनेथ नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।